सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमिति विक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमिति विक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमिति विक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमिति विक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमिति विक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं
यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः।
द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोऽयमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।